ॐ श्रीकृष्णपरमात्मने नमः अर्थ द्वादशोऽध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ता ये भक्तास्तां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः श्रीभगवानुवाच मय्या वेष्यमनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः ये, ये त्वक्षरमनिद्येषम् अव्य त्वं पर्युपासते सर्वत्र गमचिन्त्यञ्च कूटस्थमचलं ध्रुवं सन्नियं येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतैः ते रताः क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिरवाप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते तेषामहं समुद्धर्ता मृत्यु संसार सागरा भवामी न चिरा पार्ध मय्यात चेतसा मयि मन आतस्व मयि बुद्धि निवेशया निवशिष्यसी मयि अथ ऊर्व न संशय अथ चित्त न शक्नोि मयि स्थिम अभ्यास योग मीछा धनंजय अभ्यासे मत्कर्म परमो भव मदर्थम कर्मा क्धिम ववापसि ്्य സਤോസੀ තුു ോග ാਸരਤ सव කර පල ಯග തਤਕරಯതත්මवाանन ਸ്രയോ ഹजञාන ්‍යസաት ഞञානաධञනം विശਸ्यതதே. ध्याना कर्म फल त्याग त्यागा चातिरन अद्वेष्टा सर्वूता न मैत्र करुण एव निर्मो निरहंकार संतुष्ट सतत योगी यता दृढ़ निश्चय यो मद्भक्त मे प्रिय यस्मा द्विजते लोक लोका नो द्विजते चय हर्षमर्ष दक्षः उदासीनो गतव्यतः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न रुष्यति न द्वेष्टि न शोषति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशित्रोऽस मित्रे चा तथा मानापमानयोः शीतोष्णसुखदुःखेषु समस्सङ्गविवक्षितः तुल्यनिन्दास्तुतिर्मौनि सन्तुष्टो यान केनचित् अनिकेत अनिकेतस्थिरमतिः अनि भक्तिमान् मे प्रियो नरः ये धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धदानामत्परमाः भक्तास्येतीव मे प्रियाः ॐ तस्तदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णन संवाद नाम द्वादशोध्याय मामेकं शरणं व्रजा अहम वा सर्वपेभ्य मोक्ष यशा मासुष ओं श्रीकृष्णापणमस्तु